मुनित्रयं नमस्कृत्य तदुक्तिः तदुक्ते परिभाव्य च परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं व्याकरणसिद्धान्तकौमुदीयं विरच्यते। विरच्यते। इदानीम् अग्रे सूत्रं वर्तते। हलो यमां यमि लोपः इति पाठितं खलु। तत्र हलो यमां यमि लोपः हलपरेषां यमां लोपः स्याद्वा यमि इति लोपपक्षे द्वित्वाभावपक्षे च एकं रूपं तुल्यं। लोपारंभफलं तु आदित्यो देवता अस्य इत्यादित्यं हविः इत्यादौ यमां यमि लोपः इति भवतु तत्सर्वं सञ्जातमिति मन्ये। अनन्तरं किं सूत्रं वर्तते? येचो यवायावः खलु। येचो यवायावः येचः अयवायावः इति द्विपदात्मकं सूत्रं वर्तते। तत्र अयवायावः इति द्वन्द्वसमासः। तत्र ऐ च औ च आय् च आव् च इति विग्रहवाक्यम्। ऐ च औ च आय् च आव् च अयवायावः इति विग्रहवाक्यं भवति। अत्र इको यणचि इति सूत्रेण अचि इत्यनुवर्तते। इको यणचि इति सूत्रेण अचि इत्यनुवर्तते। एवम् अत्रापि यथासंख्यमनुदेशः समानाम् इति परिभाषया एकारस्य अय् ओकारस्य औ ऐकारस्य आय् औकारस्य आव् इति प्रत्ययाः इति आदेशाः भवन्ति। यथासंख्यमनुदेशः समानाम् इत्युक्ते उद्देश्यं समसंख्यम् एवं आदेशाः अपि समसंख्याकाः एव भवन्ति चेत् तत्र यथासंख्यम् इति परिभाषा प्रवर्तते। उदाहरणार्थं यदि लौकिक उदाहरणम् एवं भवति, शत्रून् मित्राणि विपत्तिश्च जयरञ्जय भञ्जय इति। शत्रून् मित्राणि विपत्तिश्च जयरञ्जय भञ्जय इति। तत्र किं करोति भवान्? कथम् अन्वयं करोति? शत्रून् मित्राणि, शत्रून् इत्युक्ते शत्रवः जानाति। एवं मित्राणि स्नेह कश्चन सुहृत् इत्यर्थः। विपत्तिश्च नाम आपत्तिः अस्माकं जीवने भवति खलु, आपत्तिः विपत्कालः तादृशः। तत्र जय रञ्जय भञ्जय इत्यस्ति। जय इत्यस्य तत्र जयं स्वीकरु भवान् जयतु इत्यर्थः। रञ्जय इत्यस्य आनन्दं जनय इत्यर्थः। भञ्जय इत्यस्य तस्य किं भागं कर्तव्यम् इत्यर्थः। तथा च अत्र शत्रून् मित्राणि विपत्तिश्च जय रञ्जय भञ्जय इत्युक्ते शत्रून् रञ्जय, मित्राणि जय, विपत्तिश्च भञ्जय इति अन्वयं करोति वा भवान्? कथम् अन्वयं करोति? एवमेव आचार्य, शत्रून् रञ्जय, मित्राणि जय, विपत्तिश्च भञ्जय। एवम् अन्वयं करोति वा? कुत्रापि मित्राणि जय इत्यर्थः भवति वा? शत्रून् रञ्जय, यदि शत्रून् रञ्जय इत्यस्य अयमर्थः शत्रवः शत्रून् आनन्दं जनय इत्यभिप्रायः। शत्रूणां कृते वयम् आनन्दं यदि दास्यामः, अतः किं कर्तव्यं? तत्र शत्रून् जय इति अन्वयम्। एवं मित्राणि रञ्जय, मित्राणां कृते आनन्दं जनय इत्यर्थः। विपत्तिश्च भञ्जय इत्यर्थः, तस्य नाशं करोतु इति। भञ्जय इत्यस्य नाशं करोति। एवञ्च यथासंख्यम् इति सूत्रस्य परिभाषायाः अत्र उदाहरणं भवति। अर्थात् शत्रून् मित्राणि विपत्तिश्च इति उद्देश्यं त्रीणि पदानि, उद्देश्यानि त्रीणि पदानि वर्तन्ते। तत्र अन्वयः अपि त्रीणि
क्रियापदानि वर्तन्ते अतः अन्वयार्थं तथैव कर्तव्यं जय रञ्जय शत्रुञ्जय मित्राणि रञ्जय विपत्तिश्च भञ्जय इति अन्वयः कर्तव्यः यथासङ्ख्यत्वात् तद्वत् अत्रापि एचः अयवायावः इति अस्ति सूत्रम् एचः अयवायावः इत्यत्र एचः एज्वर्णः नाम तत्र कति वर्णाः भवन्ति एज्वर्णे एवो ऐ औ इति चत्वारि अक्षराणि भवन्ति चत्वारि अक्षराणि तद्वत् अत्र आदेशाः अपि कति अय् औ आय् आव् इति चत्वारि आदेशपदानि भवन्ति अतः अत्र यथासङ्ख्य इति सूत्रे परिभाषया क्रमात् भवन्ति अर्थात् क्रमात् भवन्ति इत्युक्ते एकारस्य अयु इत्यादेशः ओकारस्य औ इत्यादेशः ऐकारस्य आय् इति औकारस्य आव् इति आदेशः भवति इत्यर्थः लभ्यते इति क्रमात् यथासङ्ख्यसूत्रपरिभाषा सूत्रभाष्यरीत्या एवं अवगन्तव्यं भवति व्यवस्था ज्ञेया भवति इत्यर्थः अत्र उदाहरणानि भवन्ति हरये विष्णवे नायकः पावकः इत्यादि अत्र कश्चन आक्षेपः भवति भोः अय् औ आय् आव् इति आदेशाः इत्युक्तवन्तः पूर्वं स्मर्यते इति मन्ये पूर्वम् अहं पाठितवान् हलन्त्यम् इति सूत्रे हलन्त्यम् इत्यस्ति सूत्रं तस्य सूत्रस्य कः अर्थः हलन्त्यमिति सूत्रस्य हलन्त्यमिति हल् इति सूत्रे अन्त्यम् इत् स्यात् इति तत् प्रथमं सूत्रं द्वितीयं सूत्रं द्वितीयं सूत्रं तदनन्तरम् आदिरन्तेन सहित नैव नैव उपदेशे उपदेशे अन्त्यं हल् इत् स्यात् इति उपदेशाद्योच्चारणम् एवञ्च उपदेशे अन्त्यं हल् इत् स्यात् इत्युक्तवन्तः तत्र उपदेशाः के उपदेशः नाम कः धातुसूत्रಗಳು ಉಣಾದಿ ವಾಚ್ಯಲಿಂಗಾನುಶಾಸನಂ ಆಗಮ ಪ್ರತ್ಯಯಾದೇಶ ಉಪದೇಶಃ ಆಗಮ ಪ್ರತ್ಯಯ ಆದೇಶಾः उपदेशः प्रकीर्तिताः इति एवञ्च आदेशाः अपि उपदेशाः भवन्ति अत्र येचां स्थाने अत्र यद्यपि येचः इति षष्ठी वर्तते इति कृत्वा तत्र किं भवति षष्ठीस्थाने योगः इति सूत्रेण येचः स्थाने अयवायावः स्युः इत्यभिप्रायः तथा च येचः स्थाने अयवायावः भवन्ति चेत् तत्र आदेशः कः अय् औ आय् आव् इत्यादेशाः तथा च आदेशाः भवन्ति चेत् आदेशाः अपि किं भवन्ति उपदेशाः भवन्ति आदेशाः उपदेशः तथा च उपदेशः नाम आद्योच्चारणं महर्षिपाणिना यत् अस्माभिः नोक्तं तेन प्रथमतया उच्चारितं तत्सर्वमपि उपदेशं ते सर्वेपि उपदेशाः भवन्ति तथा च अय् इति उच्चारणं तावत् अनेनैव कृतं वर्तते महर्षिपाणिनिना अतः अय् औ आय् आव् इत्यत्र विद्यमान अन्ते विद्यमान हल् वर्णस्य लोपः स्यात् इति लोपः स्यात् भोः तत्र कथम् इत्संज्ञा वर्तते इत्संज्ञा यदि भवति चेत् लोपः कथं भवति इति चेत् तत्र सूत्रं वक्ति तस्य लोपः इति तस्य लोपः तस्य इतः लोपः स्यात् इति तस्य इतः तस्य इत्युक्ते अर्थात् यस्य इत्संज्ञा वर्तते तस्य इतः इत्संज्ञाभूतस्य वर्णस्य लोपः भवति इत्यर्थः इत्संज्ञा तत्र अस्य इत्संज्ञा वर्तते कथम उपदेशे अन्त्यं हल् इत् स्यात् हलन्त्यम् इति सूत्रेण तावत् इत्संज्ञा वर्तते इत्संज्ञायाः सत्वात् अनेन सूत्रेण लोपः स्यात् इति तथा च इति यकार वकारयोः लोपे प्राप्ते तत्र लोपः न भवति इति वक्ति सत्यं खलु अत्र लोपस्य अवकाशः विद्यते खलु
लोपस्य अवकाशः विद्यते न? आचार्य हाँ, आचार्य तथा च अत्र लोपस्य अवकाशः वर्तते इति कृत्वा अनेन सूत्रेण तस्य लोपः इति सूत्रेण लोपः स्यात् इत्याक्षेपे कृते तत्र वक्ति यवयोः लोपः न भवति इति। कुतः इत्युक्ते तत्र वक्ति उच्चारणसामर्थ्यात् इति। उच्चारणसामर्थ्यात् यदि महर्षि पाणिनेः बुद्धौ अस्य लोपः स्यादित्यभिप्रायः स्यात् तदा अयवायावः इति यकारवकाराणां मेलनं कृत्वा तत् आदेशाः भवन्ति इति नोच्येत। परन्तु यकारस्य मेलनं कृतवान् वर्तते। अय अव आय् आव् इति यकारवकारयोः तत्र श्रवणात् उच्चारणसामर्थ्यात् तस्य लोपः न भवति। यदि लोपः भवति चेत् तर्हि कुतो वा तत्र उच्चारणं कर्तव्यम्? उच्चारणस्य किं प्रयोजनं वर्तते? किमपि प्रयोजनं नास्ति। तत्र किमपि प्रयोजनं नास्ति इति कृत्वा कुतो वा तस्य उच्चारणं प्रथमं कृत्वा अनन्तरं तस्य शिरच्छेदः कुतः कर्तव्यः? लौकिके उदाहरणं भवति। लोके तावत् यदि ಈ ಜಂತೂನಾಂ ಬಲಿಂ ದದಾತಿ ಖಲು, ಯತ್ರ ಕುತ್ರಾಪಿ ಈ ದೇವಿ ಆರಾಧನಂ ಭವತಿ ಚೇತ್ ತತ್ರ ಜಂತೂನಾಂ ಬಲಿಂ ದದಾತಿ. ಜಂತೂನಾಂ ಬಲಿ ಸಮಯೇ ಪ್ರಾಣಿನಾಂ ಕಿಂ ಕುರ್ವಂತಿ ತದಾ ತಸ್ಯ ಸ್ನಾನಾದಿಕಂ ಪ್ರಥಮಂ ಕೃತ್ವಾ ಆರಾಧನಂ ತಸ್ಯ ತಿಲಕಾದಿಕಂ ಧೃತ್ವಾ ಅನಂತರಂ ಮಾಲಯ ಅಲಂಕರಣಾದಿಕಂ ಕೃತ್ವಾ अनन्तरं तस्य शिरच्छेदनं कुर्वन्ति. कुतो वा शिरच्छेदनमेव क्रियते चेत् प्रथमतः तस्य अलङ्कारादिकं कुतो वा कर्तव्यं? तद्वत् अत्रापि यदि यकारस्य वकारस्य च लोपः भवति चेत् तर्हि प्रथमतः तस्य उच्चारणं किमर्थं कृतं? उच्चारणस्य एवमेव अयवायावः इत्यत्र एवं आ आ इति वक्तुं शक्यते खलु, तावता एव अलं। परन्तु यकारवकारयोः उच्चारणं कृत्वा अनन्तरं तस्य लोपः क्रियते चेत् व्यर्थं भवति। अतः उच्चारणसामर्थ्यात् अत्र कथयति लोपः न भवति इति। लोपः न भवति, उच्चारणसामर्थ्यात् लोपः न भवति इति। अतः अत्र लोपः न भवति चेत् तदा किं भवति? एवञ्च इत्संज्ञा अपि इह न भवति। इत्संज्ञायाः प्रयोजनमेव लोपः, परन्तु लोपः यदि न भवति तर्हि इत्संज्ञा अपि अत्र न भवति इत्यर्थः। एवञ्च अर्थात् एवञ्च इत्युक्ते एवञ्च इत्यस्य अयमभिप्रायः यकारवकारयोः लोपाभावे च इत्संज्ञा अपि न भवति इत्यर्थः। इत्संज्ञा अपि न भवति। तथा च इत्संज्ञा अपि न भवति इति कृत्वा हरये विष्णवे नायकः हरे ये इत्यस्ति ङे इति प्रत्ययः हरे ङे इति हरे ङे इत्यवस्थायाम् अनेन सूत्रेण येचो यवायावः इति सूत्रेण येचः क्रमात् अय् अव् आय् आव् एते स्युः अचि। एवञ्च अज्वर्णः परे वर्तते एकारः। एवञ्च हरे इत्यत्र एकारः वर्तते, एकारस्य अयु इत्यादेशः भवति हरयु ये हरये इति रूपं सिद्ध्यति। एवं विष्णो ये इत्यवस्थायां विष्णो इत्यत्र विद्यमान ओकारस्य अवादेशः भवति विष्णवु ये विष्णवे इति भवति। नै अकः इत्यस्ति, नै इत्यत्र ऐकारस्य आय् इत्यादेशः भवति, तथा च नायकः इति रूपं सिद्ध्यति आयादेशे। पौ अकः इत्यवस्थायां तत्र पौ इत्यत्र विद्यमान औकारस्य आवादेशः भवति, तथा च तत्र पावकः इति रूपं सिद्ध्यति इत्यभिप्रायः। परन्तु अस्मादुपरि अपि भवतः यदि प्रश्नः भवति चेत् पृच्छतु, नो चेत् अहमेव प्रश्नम् उद्भाव्य उत्तरं दास्यामि। अत्र उच्चारणसामर्थ्यात् लोपः न भवति इत्युक्तवन्तः, सत्यं खलु?
उच्चारणसामर्थ्यात् लोपः न भवति अतः इत्संज्ञापि न भवति इत्युक्तवन्तः। अस्मादुपरि कोऽपि प्रश्नः विद्यते वा? संज्ञा एवं च उच्चारण सामर्थ्य लोपान रूपं सिद्ध्यति एव च। तदुपरि प्रश्नः? तदुपरि प्रश्नः यदि विद्यते अहं वदामि। तत्र एवमपि प्रश्नं कर्तुं शक्नुमः। किमित्युक्ते भोः उच्चारणसामर्थ्यात् लोपः न भवति इत्युक्तवन्तः, परन्तु एवं एषा युक्तिः सर्वत्रापि भवति। एषा युक्तिः सर्वत्रापि कुतः इत्युक्ते इदानीं पश्यतु, रमुधातुः वर्तते रमुक्रीडायाम् इति। रमुधातोः किं भवति? घञ् इति प्रत्ययः आदेशः, घञ् इति प्रत्ययः परे भवति। घञ् प्रत्ययः, घञ् प्रत्यये तावत् तत्र घकारस्य एवं ञकारस्य च इत्संज्ञा वर्तते। इत्संज्ञा वर्तते इति कृत्वा तस्य लोपः भवति। तत्र केवलम् अकारः शिष्यते। रम आ इत्यवस्थायां तत्र आदिवृद्धिः भवति, तदा राम इति रूपं सिद्ध्यति। परन्तु तत्रापि एवमेव वक्तुं शक्यते। गो ञकारः वर्तते, ञकारस्य उच्चारणं प्रथमं कृतं वर्तते, अनन्तरं तस्य लोपः क्रियते। इत्संज्ञां कृत्वा तस्य लोपः क्रियते। कुतः? उच्चारणसामर्थ्यात् तत्रापि लोपः न भवति इति वक्तुं शक्यते खलु। यथा येचोयवायावः इत्यत्र कथं तत्र अय अवु इत्यादिषु यकारवकारयोः उच्चारणसामर्थ्यात् लोपः न भवति इति व्याख्यानं कृतं भवता, तद्वत् अत्रापि अर्थात् घञ् प्रत्ययस्य विधाने अपि ञकारस्य लोपः भवति इति। तत्र उच्चारणं कृतं खलु, उच्चारणसामर्थ्यात् तत्रापि लोपः न भवति इति वक्तुं शक्यते। समानन्यायः खलु। एवं तथा च तत्रापि लोपः न भवति इति वक्तुं शक्यते। एवं सर्वत्रापि एकम् उदाहरणं दत्तवान् अहं, परन्तु सर्वत्रापि एवमेव वक्तुं शक्यते, परन्तु तथा वक्तुं न शक्नुमः। अत्रैव तथा कुत्र उच्चारणसामर्थ्यात् लोपः न भवति इति वक्तुं शक्यते चेत् यत्र किमपि प्रयोजनं नास्ति, किमपि प्रयोजनं नास्ति तत्र, अर्थात् उच्चारणसामर्थ्यादित्युक्ते सामर्थ्यं नाम यत्र उच्चारणस्य किमपि प्रयोजनं नास्ति तत्र तावत् लोपः न भवति इति वक्तुं शक्यते। परन्तु यत्र प्रयोजनान्तरं विद्यते, तत्र प्रयोजनान्तरम् अर्थात् यत्र उच्चारणं क्रियते तत्र प्रयोजनान्तरं नास्ति चेत् तत्र वैयर्थ्यं स्यात्, सर्वथा वैयर्थ्यं। यत्र सर्वथा वैयर्थ्यं भवति तत्रैव उच्चारणसामर्थ्यात् लोपः न भवति इत्यभिप्रायः। परन्तु घञ् प्रत्यये सति, रमुधातोः घञ् प्रत्यये सति तत्र ञकारस्य लोपः भवति। ञकारस्य लोपे तावत् प्रयोजनान्तरं वर्तते। किं प्रयोजनम् इत्युक्ते ञकारस्य लोपे आदिवृद्धिः भवति। रेफोत्तर अकारस्य वृद्धिरूपप्रयोजनं वर्तते। तथा च प्रयोजनान्तरं विद्यते इति कृत्वा तत्र लोपे सति प्रयोजनान्तरं वर्तते, अतः तस्य लोपः एव भवति। परन्तु यकारस्य लोपे कृते अत्र अय अवु आय् आव् इत्यादिषु यकार वकारयोः लोपे कृते नास्ति किमपि प्रयोजनम्। एवञ्च प्रयोजनं किमपि नास्ति लोपे कृतेपि, अतः तत्र अर्थात् प्रयोजनान्तरस्य अभावात् व्यर्थमेव भवति। तथा च तादृशस्थले तावत् उच्चारणसामर्थ्यात् लोपः न भवति इत्यभिप्रायः। एवम् अवगतं वा? आं सर्। एवम् अभिप्रायः भवति। भवतु। अनन्तरं सूत्रं विद्यते वान्तो इ प्रत्यये इति। वान्तः इ प्रत्यये इति त्रिपदात्मकं सूत्रं वर्तते। त्रिपदात्मकं सूत्रम्। अत्र
येचः येचो यवायावः इति सूत्रेण येचः इत्यनुवर्तते येचः इति तथा च येचः वान्तः इ प्रत्यये एवम् अत्र इ इत्यस्ति सूत्रे इ इति वर्णस्य ग्रहणं कृतवन्तः यकारस्य सप्तम्यन्तरूपं भवति तत् इ इति यकार यः यौ ये इति यः यौ याः इति भवति चेत् शब्दः तर्हि तत्र सप्तम्यन्ते इ इति रूपं भवति प्रत्यये इत्यप्यस्ति प्रत्यये इत्यस्य विशेषणं भवति इ इति वर्णः सप्तम्यन्तवर्णः तथा च सप्तम्यन्तपदं प्रत्यये इत्यस्य विशेषणं भवति यदि विशेषणं भवति चेत् तत्र का परिभाषा प्रवर्तते विशेषणं भवति चेत् विशेषणं भवति चेत् तत्र किञ्चित् परिभाषासूत्रं वर्तते किं तत् विशेषणं तदन्तस्य संज्ञा स्यात् येन विधिस्तदन्तस्य इत्यस्ति सूत्रम् एवं खलु विशेषणं तदन्तस्य संज्ञा स्यात् इति तथा च सूत्रार्थः एवं स्यात् तर्हि यकारान्ते प्रत्यये परे ओदौतोः अवु आव् एतौ स्तः इति कुतः येचो यवायावः इति सूत्रस्य अनुवृत्तावपि तत्र या इति वान्तः आदेशः अत्र विहितः वान्तः अर्थात् वान्त आदेशः कुत्र भवति ओकारस्य औकारस्य अतः ओदौतोः इति तत्र स्वीकृतं वर्तते तथा च यकारान्ते प्रत्यये परे ओदौतोः अवु आव् एतौ स्तः इति सूत्रार्थः सम्पद्यते परन्तु वृत्तौ तथा नास्ति यकारान्ते प्रत्यये इति नास्ति यकारादौ प्रत्यये इत्यस्ति यकारादौ प्रत्यये इति तत् कथं लब्धम् इति चेत् यद्यपि अत्र इ इति प्रत्यये इत्यस्य विशेषणं वर्तते विशेषणं तदन्तस्य संज्ञा स्यात् इति सूत्रेण तत्र तदन्तविधिः अपेक्षिता परन्तु अत्र तत्सूत्रं बाधित्वा काचन परिभाषा प्रवर्तते परिभाषा वर्तते यस्मिन् विधिस्तदादा वल्ग्रहणे इति यस्मिन् विधिः तदादा वल्ग्रहणे इति यस्मिन् विधिः अर्थात् यत्र वर्णबोधकं विशेषणं भवति वर्णबोधकम् अर्थात् अल् ग्रहणे इत्युक्ते अल् नाम वर्णपर्यायः अल् इत्युक्ते वर्णपर्यायवाची तथा च अल् ग्रहणं कृत्वा यत्र विधौ अल् ग्रहणं कृत्वा विशेषणं भवति चेत् वर्णमात्रबोधकं विशेषणं चेत् तदादौ संज्ञा भवति तदादौ आदौ इत्युक्ते अत्र इ इति वर्णग्रहणं कृतं वर्तते वर्णस्य ग्रहणं इ इति य इति यकारस्य वर्णस्य ग्रहणं कृतं वर्तते तथा च प्रत्यये इत्यस्य विशेषणत्वात् वर्णमात्रबोधकं विशेषणं नाम इ इति विशेषणं तत् आदौ संज्ञा भवति आदौ इत्युक्ते तथा च यकारान्ते प्रत्यये इति न यकारादौ प्रत्यये इति सूत्रार्थः सम्पद्यते इत्यभिप्रायः तथा च यकारादौ प्रत्यये परे ओदौतोः अवु आव् एतौ स्तः इत्यभिप्रायः अत्र उदाहरणं भवति गोर्विकारः गव्यम् इति गोर्विकारः गव्यं गोशब्दः वर्तते गोशब्दस्य किञ्चित् सूत्रं वर्तते गोर्विकारः इत्यर्थे गोपयसोर्यत् इति सूत्रं वर्तते गोपयसोर्यत् इति सूत्रेण गोशब्दात् यत् इति प्रत्ययः भवति यत् इति कश्चन प्रत्ययः यदि भवति तदा गो यत् इत्यत्र तकारस्य लोपः भवति तस्य इत्संज्ञायाः सत्वात् तथा च तत्र अनन्तरं तस्य लोपः इति लोपः भवति तथा च किं भवति गो या इत्यस्ति गो या इत्यवस्थायां
अनेन सूत्रेण अनेन वान्तोयि प्रत्यये इत्यनेन सूत्रेण किं भवति तत्र वान्तादेशः अर्थात् वान्त गो इत्यत्र ओकारः वर्तते इति कृत्वा ओकारस्य औ इत्यादेशः भवति। यदा औ आदेशः भवति तदा किं भवति गव्यं गव्यम् इति रूपं भवति। गव्यम् इत्युक्ते जानन्ति खलु गोर्विकारः गोः विकारः पयः अपि विकारः भवति तस्य गोमूत्रमपि गोमयमपि तस्यैव विकारः घृतमपि भवति एवं खलु। अत एव तेषां मेलनं कृत्वा यदि वयं स्वीकुर्मः खलु होमादिषु पञ्चगव्यम् इति दधि इत्यादिकं एवञ्च गव्यम् इत्युक्ते गोः विकारः भवति गवां विकारः भवति। अतः विकारार्थे यत् प्रत्यये सति गव्यम् इति रूपं सिद्ध्यति। पञ्चगव्यं पञ्चपदार्थानां मेलनं क्रियते चेत् गोः विकाराणां पञ्चपदार्थानां मेलनं भवति चेत् पञ्चगव्यम् इति कथ्यते। एवं अनन्तरं भवति नाव्यम् इति किञ्चित् रूपं। नाव्यम् इति नौ इत्यस्ति। नौ इत्यस्यापि नौ या इति यत् प्रत्ययः भवति तत्रापि यत् प्रत्यय तत्र नव्वयो धर्मा इति सूत्रेण नावातार्यं किञ्चित् नदी काचन नदी वर्तते तत्र जलं विद्यते। जलं केन तार्यं जलं कथं तरणं भवति तस्य तरणं इतः आरभ्य ततः गन्तव्यं चेत् नद्याः तत्र जलतारणं कथं भवति इत्युक्ते नावातार्यं भवति जलम् इति। तस्मिन् अभिप्राये नावातार्यम् इत्यस्मिन् अभिप्राये तत्र किं भवति एतादृश अर्थे नौ इति शब्दस्य नौवयो धर्मा तावदेव न सूत्रं किञ्चित् दीर्घं सूत्रं वर्तते बृहत् सूत्रं वर्तते तत् न स्मरामि इदानीमहं परन्तु तत्र एतावदेव उक्तवान् नौवयो धर्मा इति तादृशसूत्रं वर्तते। तत्र तेन सूत्रेण नौ इति शब्दात् यत् प्रत्ययः भवति। यत् प्रत्यये सति नौ या इति भवति। नौ या इत्यवस्थायां नौ इत्यत्र विद्यमान औकारस्य वान्तोयि प्रत्यये इत्यनेन सूत्रेण कुतः यकारादौ प्रत्यये परे या इति यत् प्रत्ययः वर्तते यकारादिप्रत्ययः तथा च यकारादौ प्रत्यये परे ओदौतोः आव् औकारः वर्तते आव् आदेशः भवति इत्यभिप्रायः। तथा च आवादेशे सति नाव् यं नाव्यम् इति रूपं सिद्ध्यति इति। एवं अनन्तरं भवति यद्यपि गव्यूतिः इति किञ्चित् रूपं वर्तते। गव्यूतिः इति तत् गव्यूतिः इति रूपं केनापि सूत्रेण न सिद्ध्यति। गव्यूतिः इति कुतः गोयूतिः इत्यस्ति। गोयूतिः इत्यवस्थायां तत्र अवादेशः वक्तव्यः परन्तु अवादेशसुविधायकं सूत्रम् एकं एचोयवायावः अनन्तरं सूत्रं वान्तोयि प्रत्यये। एचोयवायावः इति सूत्रेण भवति इति वक्तुं न शक्यते। कुतः तत्र एचः क्रमात् अय् अव् आय् आव् एते स्युः अचिपरे इत्युक्तवन्तः परन्तु अच्परकत्वं नास्ति तत्र गव्यूतिः इत्यत्र गोयूतिः इत्यत्र। अतः एचोयवायावः इति सूत्रेण न भवति। तर्हि अनेन सूत्रेण अर्थात् वान्तोयि प्रत्यये इति सूत्रेण भवतु नाम इत्युक्ते तेनापि सूत्रेण न भवति। कुतः तत्र किम् उक्तवन्तः यकारादौ प्रत्यये परे इति। अत्र यूतिः इति यकारादित्वं वर्तते तस्य यकारादित्वं वर्तते परन्तु न यूतिः इति प्रत्ययस्वरूपं यकारादित्वं वर्तते तत्र शब्दस्वरूपं वर्तते। यूतिः इति कश्चन शब्दः यूतिः इति तथा च शब्दस्वरूपे यकारादित्वं वर्तते न तु प्रत्ययस्वरूपभूतयकारादित्वं विद्यते तत्र। अतः अनेनापि सूत्रेण अर्थात् वान्तोयि प्रत्यये इत्यनेनापि सूत्रेण तत्र अवादेशः भवति इति वक्तुं न शक्नुमः। अतः केन भवति इत्युक्ते
इत्युक्ते तत्र केनापि सूत्रेण न भवति, परन्तु लोके तादृशव्यवहारः वर्तते इति कृत्वा तत्र लोके वेदे च वर्तते। अतः वेदे कथं भवति इत्युक्ते तत्र वक्ति गोर्यूतौ छन्दस्युपसङ्ख्यानम् इति। गोर्यूतौ छन्दस्युपसङ्ख्यानम् इति। गोशब्दस्य यूति इति शब्दे परे अपि छन्दसि उपसङ्ख्यानम्, उपसङ्ख्यानं नाम अवादेशः भवति इति ज्ञातव्यम् इत्यर्थः। तथा च गोशब्दस्य यूति शब्दे परे अपि तत्रापि किं भवति, अवादेशः भवति इति कृत्वा गव्यूतिः इति रूपं सिद्ध्यति इत्यभिप्रायः। एवमेव लोके वेदे छन्दसि इत्युक्ते वेदे इत्यर्थः। तर्हि लोके न भवति वा इत्युक्ते लोकेपि भवति। लोकेपि कथम् इत्युक्ते अध्वपरिमाणे च इति सूत्रम्। अध्वपरिमाणे च, अध्वपरिमाण अर्थात् अस्य अध्वस्य एतावत् परिमाणं वर्तते इति यदि अध्वपरिमाणे शब्दप्रयोगः क्रियते तदा अत्र गो इत्यस्य यूति शब्दे परे अपि तदापि किं भवति, अवादेशः भवति, गव्यूतिः इति रूपं सिद्ध्यति। यद्यपि अध्वपरिमाणं नाम अत्र पश्यतु, अध्वपरिमाणं नाम मार्गस्य एतादृशपरिमाणं वर्तते इति। परिमाणं किलोमीटर् इति वक्ति खलु, एतावत्पर्यन्तं वर्तते इति। दिल्लीनगरात् मथुरापट्टणं कति किलोमीटर् वर्तते इति यदि पृच्छामः तर्हि एतावत् किलोमीटर् वर्तते इति वदति भवान्। तादृशपरिमाणम् इत्यर्थः। इदानीं कश्चन काचन गौः भवति, अस्माकं देशीयगौः, भारतीयगौः भवति चेत् तादृशगौः किं करोति, गृहात् बहिर्गच्छति। किमर्थं, तृणादिकं भक्षयितुं गच्छति। तत्र तृणादिभक्षणार्थं कुत्रापि गच्छति, सायान्ने गृहं प्रति आगच्छति। यदा कदापि तस्य क्लेशः भवति चेत् यत्र कुत्रापि तत्र किं करोति, गौः अम्बा इति ध्वनिं करोति। यदा ध्वनिं करोति तदा ध्वनिः कुत्र पर्यन्तम्, अर्थात् वयं गृहे तिष्ठामः, गृहपर्यन्तमपि तस्य श्रवणं भवति चेत्, अर्थात् कुत्र वयं तिष्ठामः तावत्पर्यन्तम् अधिकतया वा यदि श्रवणं भवति चेत् तावत् परिसरः एका गव्यूतिः इत्युच्यते। गव्यूतिः इत्यभिप्रायः। एवञ्च गव्यूतिः इति लोकेपि व्यवहारः वर्तते। अर्थात् अध्वपरिमाणे, अध्व नाम मार्गः इत्यर्थः, तस्य परिमाणम् एकगव्यूतिः इति वदनकाले गोशब्दात् यूतिशब्दे परे तत्रापि किं भवति, अवादेशः भवति। तथा च गव्यूतिः इति रूपं सिद्ध्यति इत्यभिप्रायः। एवम् अवगतं खलु? एवम् अनन्तरं गव्यूतिः इत्यत्र यद्यपि यूति इति शब्दः कथं समीचीनम् इति प्रश्नं करोति, तत्सर्वं किञ्चित् व्याख्यानं वर्तते अग्रे, तत् श्वः पश्यामः। भवतु। हाँ। व्यासाय भवनाशाय श्रीशाय गुणराशये शुद्धविद्यामध्वाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्णपूजार्थं मुनिं विश्वे समष्टतो वन्दे परिविराट् प्रवर्तिनम्।